జై శ్రీరామ్ అండి ఇప్పుడు మనం భగవద్గీత ఆరవ అధ్యాయం ఆత్మ యోగంలోని పద్దెనిమిదవ శ్లోకాన్ని నేర్చుకుందాం ఈ శ్లోకాన్ని చిన్న చిన్న పదాలుగా చేసి నేను రెండుసార్లు చెప్తానండి మొదటిసారి మీరు విని రెండవసారి నాతో పాటు చెప్పండి వినియతం చిత్తం चित्तम आत्मन्येवाव आत्मन्येवाव तिष्ठते तिष्ठते निस्पृह सर्वः कामेभ्यः कामेभ्यः युक्त युक्तः इत्युच्यते इत्युच्यते तदा तदा इक आत्मनि एव अवतिष्ठते आत्मनि एव अवतिष्ठते आत्मन्येवावतिष्ठते निस्पृहः सर्वकामेभ्यः निस्पृहः సర్వ కామేభ్యః ఇకడ ఇతి ఉచ్ఛ్యతే ఇతి ఉచ్ఛ్యతే ఇత్యుచ్ఛ్యతే ఇప్పుడుండి యదా యదా వినియతం వినియతం చిత్తమ చిత్తమ ఆత్మన్యేవావ ఆత్మన్యేవావ

ఒక్కొక్క లైను నేను రెండు సార్లు చెప్తానండి ఇది కూడా మొదటిసారి మీరు విని రెండోసారి నాతో పాటు చెప్పండి యదా యదా వినియతం వినియతం ఆత్మన్యేతి ఆత్మన్యేతి सर्वकामेभ्यः निस्पृहस्सर्वकामेभ्यः सर्वकामेभ्यः युक्त इत्युच्यते तदा युक्त इत्युच्यते तदा यदा विनियतं चित्तं यदा विनियतं चित्तं आत्मन्येवावतिष्ठते आत्मन्येवावतिष्ठते निस्पृह सर्वकामेभ्यः निस्पृह सर्वकामेभ्यः युक्त इत्युच्यते तदा युक्त इत्युच्यते तदा ఇప్పుడు ఈ శ్లోకాన్ని నేను ఇరవై ఒక్కసారి చెప్తానండి మీరు కూడా నాతో పాటు చెప్పండి చిత్తం ఆత్మన్యేతిష్ట తదా యదా వినియత చిత్తం आत्मन्येवावतिष्ठते निःस्पृहः सर्वकामेभ्यः युक्त इत्युच्यते तदा यदा विनियतं चित्तम् आत्मन्येवावतिष्ठते निःस्पृहस्सर्वकामेभ्यः

आत्मन्येवावतिष्ठते निस्पृह सर्वकामेभ्यः युक्त इत्युच्यते तदा यदा विनियतं चित्तं आत्मन्येवावतिष्ठते निस्पृह सर्वकामेभ्यः युक्त तदा, यदा विनियतं चित्तम् आत्मन्येवावतिष्ठते निःस्पृहः सर्वकामेभ्यः युक्त यदा विनियतं चित्तम् आत्मन्येवावतिष्ठते निःस्पृहः सर्वकामेभ्यः युक्त इत्युच्यते तदा यदा विनियतं चित्तम् आत्मन्येवावतिष्ठते निःस्पृहस्सर्वकामेभ्यः

आत्मन्येवावतिष्ठते निःस्पृहः सर्वकामेभ्यः युक्त इत्युच्यते तदा यदा विनियतं चित्तम् आत्मन्येवावतिष्ठते सर्वकामेभ्यः युक्त इत्युच्यते तदा यदा विनियतं चित्तम् आत्मन्येवावतिष्ठते निःस्पृहः सर्वकामेभ्यः युक्त इत्युच्यते तदा यदा विनियतं चित्तम्

युक्त इत्युच्यते तदा यदा विनियतं चित्तम् आत्मन्येवावतिष्ठते सर्वकामेभ्यः युक्त इत्युच्यते तदा यदा विनियतं चित्तम् आत्मन्येवावतिष्ठते सर्वकामेभ्यः युक्त इत्युच्यते तदा यदा विनियतं चित्तम् आत्मन्येवावतिष्ठते सर्वकामेभ्यः युक्त इत्युच्यते तदा यदा विनियतं चित्तम् आत्मन्येवावतिष्ठते निःस्पृहः सर्वकामेभ्यः युक्त इत्युच्यते तदा यदा विनियतं चित्तम् आत्मन्येवावतिष्ठते निःस्पृहः सर्वकामेभ्यः युक्त इत्युच्यते तदा వినియతం చిత్తం నిస్పృహ్యుక్ ఇప్పటి వరకు మనం భగవద్గీత ఆరవ అధ్యాయం ఆత్మ సంయమయోగంలోని పద్దెనిమిదవ శ్లోకాన్ని నేర్చుకున్నాం తిరిగి పంతొమ్మిదవ శ్లోకంతో మళ్ళీ కలుద్దాం జై శ్రీరామ్ हरे राम हरे राम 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 हरे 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 कृष्ण हरे कृष्ण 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 हरे हरे